बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत चतुर्थ स्कंधे अथ अष्टमो अध्यायः। श्री मैत्रेय उवाच। सनकाद्या नारदश्च ऋभुर्हंसोरुणयतिः नैते ग्रहान् ब्रह्मसुता ह्यावसन्नूर्ध्वरेतसः मूर्ध्मरसा धर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूतमिथुनं तत्तु निरतिर्जग्रहे प्रजः तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च यद्दुरुक्तिः स्वसा कलिः दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तम तयोश्च मिथुनं जज्ञे यातनान्निरयस्तथा संग्रहेण मया ख्यातः प्रतिसर्गस्तवानघ त्रिः श्रुत्वैतत् पुमान् पुण्यं विधुनोत्यात्मनो मलम् अथातः कीर्तये वंशं पुण्यकीर्तेः कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरंशासु जन्मनः प्रियव्रतोत्तानपादौ शतरूपापतेः सुतौ वासुदेवस्य कलया रक्षायां जगतः स्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसी प्रत्युर्नेतरायत्सुतो ध्रुवः एकदा सुरुचेः पुत्रम् अङ्कमारोप्य लालयन् उत्तमं नारुरुक्षन्तं ध्रुवराजाभ्यनन्दत तथा चिकीर्षमाणं तं सम्पत्न्यास्तनयं ध्रुवं सुरुचिः शृण्वतो राज्ञः शीर्ष्यमाहाति गर्विता न वत्स नृपतेर्धृष्णयं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षावपि नृपात्मजः बालोऽसि बतनात्मानम् अन्यस्त्रीर्गर्भसम्भृतं नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः तपसाराध्य पुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदीच्छसि नृपाशनं। श्री मैत्रेय उवाच। मातुः सपत्न्याः सदुरुक्तविद्धः स्वसनृसादण्डहतो यथा हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशं तं निःश्वसन्तं स्फुरिताधरोष्ठं सुनीतरुतसङ्ग उदूह्य बालं निशम्य तत्पौरमुखान्नितान्तं सबेव्यथे यद्गदितं सपत्न्या श्रोत्सृज्य धैर्यं विललापशोक दावाग्निनादावलतेव बाला वाक्यं सपत्न्याः स्मरति सरोज श्रियादृशा बाष्पकलामुवाह दीर्घं श्वसन्ति व्रजनस्य पारम् अपश्यति बालकमाह बाला मामङ्गलं तात परे सुमंस्था भुङ्क्ते जनो यत्
परदुःखदस्तत् सत्यं शुरुच्याभिहितं भवान्मे यद् दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा बूढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरास्त्वम् उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्वं विभावनायात् गुणाभिपत्तेः अजोऽध्यतिष्ठत् खलु पारमेष्ठ्यं पदं जितात्मं स्वसनाभिवन्द्यम् तथा मनुर्वो भगवान् पितामहो यमेकमत्या पुरुदक्षिणैर्मखे इष्ट्वाभिपेदे दुर्वापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यं तमेव वत्साश्रयभृत्य वत्सलं मुमुक्षिभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्य वस्थाप्य भजस्व पुरुषं नान्यं ततः पद्मपलासुलोचनात् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमाणया। श्रीमैत्रेय उवाच। एवं सञ्जल्पितं मातुराकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चक्रां पितुः पुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितं स्पृष्ट्वा मूर्धन्यघ्नेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गं रक्ष्यतां बालोऽप्ययं हृदा धत्ते यत् समादुर्षद्वचः। श्रीनारद उवाच। नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्ष्यामः कुमारस्य सक्तस्य क्रीडनादिषु नाधुनाप्यवमानं ते सम्मानं वापि पुत्रक लक्ष्यामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमाने अपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत्ततस्तात् तावन्मात्रेण पुरुषः तैवोपसादितं यावद् वीक्षेश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत् प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निसङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निर्वर्ततामेष निर्बन्धस्थो निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्देव विहितं सतेन सुखदुःखयोः आत्मानं तोषयन् देहि तमसः पारमृच्छति गुणाधिकान् मुदं लिप्सेद् अनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन् न तापैरभिभूयते। श्री ध्रुव उवाच। सोऽयं समो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसां दुर्दर्शोऽस्माद्विधैस्तु यः अथापि मे विनीतस्य
छात्रं घोरमुपेयुषः सुरुच्या दुर्वचो वाणैर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोः साधुवर्त्र मे ब्रूह्यस्मत्पितृभिर्ब्रह्मन् नन्यैरप्यनधिष्ठितं नूनं भवान् भगवतो यो अङ्गजः परमेष्ठिनः विदुतन्नते वीणां हितार्थं जगतोर्कवत्। श्री मैत्रेय उवाच। इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याह तं बालं सद्वाक्यमनुकम्पया। श्री नारद उवाच। जनन्याभिहितः पन्थाः स वै निःश्रेयसस्य ते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं यैच्छ्रेययात्मनः एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात् गच्छ भद्रं ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरेः स्नात्वानुशवनं तस्मिन् कालिन्द्याः सलिले शिवे कृत्वोचितानि निवसन्नात् मनः कल्पितासनः प्राणायामेन त्रिव्रता प्राणेन्द्रियं मनोमलं शनैर्व्युदस्याभिध्या येन्मनसा गुरुणा गुरुं प्रसादाभिमुखं शश्वत प्रसन्नवदनेक्षणं सुनासं सुभ्रुवं चारु कपोलं सुरसुन्दरं तरुणं रमणीयाङ्गम् अरुणोष्ठे क्षणाधरं प्रणताश्रयणं रमणं शरण्यं करुणार्णवं श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदापद्मैरभिव्यक्तचतुर्भुजं किरीटिनं कुण्डलं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं मनोनयनवर्धनं पदभ्यां नखमणिश्रेण्या बिलसद्भ्यां समर्चितां हृत्पद्मकर्णिकाधिष्ण्यम् आक्रम्यात्मन्यवस्थितं स्मयमानं विध्यायेत् सानुरागावलोकनं नियतेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया तूर्णं सम्पन्नं न निवर्तते जप्यश्च परमो गुह्यः श्रूयतां मे नृपात्मजः यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान्। ॐ नमो भगवते वासुदेवाय। मन्त्रेणानेन देवस्य कुर्याद् द्रव्यमयीं बुधः सपर्यां विविधैर्द्रव्यैर्देशकालविभागवित् सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः शस्ताङ्गकुरांशुकैश्चार्चे तुलस्या प्रियया प्रभुं लब्ध्वा द्रव्यमयीमर्चां छित्यं वादिषु वार्चयेत् आभृतात्मा मुनिः शान्तो यतवाङ्गमितवन्यभुक् स्वेच्छावतारचरितैर्
अचिन्त्य निजमायया करिष्यत्युतं श्लोकस्तद्ध्यायेद् हृदयङ्गम्। परिचर्या भगवतो यावत्याः पूर्वसेविताः ता मन्त्रहृदयेनैव प्रयुञ्जान्मन्त्रमूर्तये। एवं कायेन मनसा वचसा च मनोगतं परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया। पुंसां मायिनां सम्यग् भजतां भाववर्धनः श्रेयो दिशत्यभिमतं यद्धर्मादिषु देहिनां। विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयशा तं निरन्तरभावेन भजेत्ताद्धा विमुक्तये। इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितं। तपोवनं गते तस्मिन् प्रविष्टोऽन्तःपुरं मुनिः अर्हितार्हणको राज्ञा सुखासीन उवाच तं। श्री नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता। किं वा नरेष्यते कामो धर्मो वार्थेन संयुतः। राजोवाच सुतो मे बालको ब्रह्मन् स्त्रैणेना करुणात्मना निर्वासितः 5 वर्षः सह मात्रा महान् कविः। आप्यनाथं वने ब्रह्मन् मास्मादन्त्यर्भकम्ब्रकाः श्रान्तं शयानं क्षुधितं परिम्लानमुखाम्बुजम्। अहो मेऽवत दौरात्यं स्त्रीजितस्योपधारये योऽङ्कं प्रेम्णा रुक्षन्तं नाभ्यनन्दं सत्तमः। श्री नारद उवाच मामा शुचः स्वतनयं देवगुप्तं विशाम्पते तत्प्रभावं विज्ञाय प्रावङ्क्ते यद्यशो जगत्। सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः एष्यत्यचिरतो राजन् यशो विपुलयंस्तौ। श्री मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विश्रुत्य जगति पतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत्। तत्राभिषिक्तः प्रयतस्ताम् उपोष्य विभावरीं समाहितः पर्यचरदृश्यात् देशेन पुरुषं। त्रिरात्रान्ते कपित्थवदराशनः आत्मव्रत्यनुसारेण मासं अर्चयन् हरिं। द्वितीयं च तथा मासं षष्ठेर्भको दिने तृणपर्णाधिभिः शीर्णैः कृतान्नो व्यर्चयद् विभुम्। तृतीयं चानयन्मासं नवमे हनि अभक्ष उत्तमश्लोकम् उपाधावत् समाधिना। चतुर्थमपि वै मासं द्वादशे हनि वायुभक्षो जितश्वासो ध्यायन् देवमधारयत्। पंचमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः। सर्वतो मन आकृष्य हृदि भूतेन्द्रियाश्रयं ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चिनापरम्। आधारं महदादीनां प्रधानपुरुषेश्वरं ब्रह्मधारयमाणस्य
त्रयो लोकाश्च कंपिरे। यदैकपादेन स पार्थिवार्भक तस्थौ तदङ्गुष्ठनिपीडितामहे न नाम तत्रार्धमिभेन्द्रतिष्ठिता तरीव शव्येतरतः पदे पदे तस्मिन्नभिध्यायति विश्वमात्मनो द्वारं निरुध्य सुमनन्यया धिया लोकान्निरुच्यवासनिपीडिता भृशं सलोकपालाः शरणं ययुर्हरिं। देवा ऊचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिलसत्त्वधाम्नः विधेहि तन्नो व्रजिनाद् विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं। श्री भगवान उवाच मा भैष्टबालं तपसो दुरत्ययान् निवर्तयिष्ये प्रतियात स्वधाम यतो हि वः प्राणनिरोध आसीत् दौतान्पादिर्मयि संगतात्मा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थ स्कंधे ध्रुवचरिते अष्टमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ नवमो अध्यायः। श्री मैत्रेय उवाच स एवमुत्सन्नभया उरुक्रमे कृतावनामः प्रययुस्त्रिविष्टपं सहस्रशीर्षापि ततो गरुत्मता मधोर्वनम्रत्यादिद्रक्षया गतः सा वै धिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श तद्दर्शनेनागतसाध्वसाचिताव वन्दात् बवन्दताङ्गं विनमय्य दण्डवत् द्रगभ्यां प्रपश्यन् प्रपीवन्निवार्भक चुम्बन्निवास्येन भुजैरिवाश्लिषन् सतं विवक्षन्तं तद्विदं हरे ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले सा वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञातपरातं निर्णयः तं भक्तिभावोऽभिगृणाद् सत्वरं परिश्रुतोरुषभसं ध्रुवक्षितिः। श्री ध्रुव उवाच ध्रुवक्षितिः योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सजीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्रणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदात्मशक्त्या मायाख्ययोर्गुणया महदाध्यशेषं सृष्टवानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु बुद्विभासि त्वदत्तया वयुन येदमचष्ट विश्वं सुप्त प्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्गे शरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तौ मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतो अर्चन्ति कल्पकतरुं गुणपोपभोग्यम् इच्छन्ति यत्स्पर्शजं निरयेऽपि नृणां या निर्वृतिस्तनुभृतां तव पादपद्मं ध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वं हिमन्यपि नाथ मा भूत किं त्वन्तकाशिलो
किं त्वन्तकाशी लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्त महतां मलाशयानां येनाञ्जसोल्बणमुर्व्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः न ते स्मरत्यतितरां प्रियमेषमर्त्यं ये चान्वदाः सुतसुहृद ग्रहवेत्तदाराः ये त्वब्जनाभ भवते पदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यङ्गद्विजसरीसृप देवदैत्ये मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्थविष्ठमजते महदाद्यनेकं नातः परं वेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगन् अनन्तसखस्तदङ्के यन्नाभिसिन्धुरुहा काञ्चन लोकपद्म गर्भे ध्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान्त्रयधीशः यद्बुद्ध्यवस्थितं खण्डितया स्वद्रष्टया द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये यस्मिन् विरुद्धगतयो ह्यनुसम्पतन्ति विद्यादयो विविध शक्तयानुपूर्व्यात् तद्ब्रह्म विश्वभवम् एकम् अनन्तमाद्य मानन्दमात्रं विकारमहं प्रपद्ये सत्याशिषो हि भगवन् तव पादपद्मम् आशीषस्तथानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वासेव वत्सकमनुग्रहकातरोष्मान् मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्देदम् अब्रवीत्। श्री भगवान् उवाच वेदाहं ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापमपि सुव्रत नान्यैराधिष्ठितं भद्र यद्व्राजिष्णुध्रुवक्षिते यत्र ग्रहक्षताराणां ज्योतिषां चक्रमाहितं मेढ्यां गोचक्रवत्स्थाश्नु परस्तात् कल्पवासिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो ये वनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंश्रयः षट्त्रिंशद्वर्षसाहस्रं रक्षिता व्याहतेन्द्रियः त्वद्भ्रातेर्युत्तमे नष्टे मृगयायां तु तन्मनाः अन्वेषन्ति वनं माता दावाग्निं सप्रवेक्ष्यति इष्ट्वा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिभ्यस्त्वं यतो नावर्तते गतः। श्री मैत्रेय उवाच इत्यर्चिता स भगवान् तिदिश्यात्मनः पदम्
इत्यर्चितः स भगवान् इति दिस्यात्मनः पदं बालस्य पश्यतो धाम स्वं गादगरुणध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीतोऽभ्यगात्पुरं। श्रीविदुर उवाच सुदुर्लभं यत् परमं पदं हरे मायाविनस्तच्चरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थम् इवैकजन्मना कथं स्वमात्मानमन्यतार्थवित्। श्री मैत्रेय उवाच मातुः सपत्न्या बागबाणैर्हृदि विद्धस्तु तान् स्मरन् नेच्छन् मुक्तिपतेर्मुक्तिं तस्मात् तामुपेयिवान्। श्री ध्रुव उवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिर्मुष्य पादयोश्छायामुपेत्यापगतः पृथङ्मितिः मतिः। अहोवत ममानात्म्यं मन्दभाग्यस्य पश्यत भवच्छिदः पादमूलं गत्वा याचेयदन्तवत् मतिर्विदूषिता देवैः पतद्भिर्सहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहि समसत्तमः दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्येदुतीयेप्स्यसि भ्रातृव्यज बृहद्रुजा मयैतत् प्रार्थितं व्यर्थं चिकित्सेव गतायुषि प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदं याचेऽहं भवं भाग्यविवर्जितः स्वराज्यं यच्छतो मौढ्यान् मानो मे भीक्षितो बत ईश्वरात् क्षीणपुण्येन फलीकारनिवाधनः। श्रीमैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषतात् भवादृशा जनाः वाञ्छन्ति तद्दास्यमृतीर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्तं सम्परेत्य यथागतं राजा न श्रद्धे भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन धर्षितः वार्ताहर्तुरतिप्रीतो हारं प्रादान्महाधनम् सदस्वं रथमारुह्य कार्तस्वर्परिष्कृतं ब्राह्मणैः कुलवृद्धैश्च पर्यस्तो मात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरात्तूर्णम् आत्मजाभीक्षणोत्सुकः सुनीतिः सुरुचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिविकां सार्धम् उत्तमेनाभिजग्मतुः तं दृष्टोपवनाभ्यास आयान्तं तरसा रथात् अवरुह्य नृपस्तूर्णम् आसाद्य प्रेम विह्वलः परिरेभेङ्गजं दोर्भ्यां दीर्घोत्कण्ठमनाः श्वसन् विश्वक्सेनाङ्घ्रिसंस्पर्श हताशे साघबन्धनम् अता जिघ्रन्मुहुर्मुग्नि शीतैर्नयनवारिभिः स्नापयामास तनयं जातोद्दाम मनोरथः अभिवेद्य पितुः पादाव आशीर्भिश्चाभिमन्त्रितः ननाम मातरौ श्रीष्णा सत्कृतः सज्जनाग्रणीः सुरुचिस्तं समुत्थाप्य पादावनतं
अर्भकं परिष्वज्याह जीवेति बाष्पगदगदया गिरा। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः नस्तस्मै नमन्ति भूतानि निम्नमापयोस्वयम्। उत्तमश्च ध्रुवश्चो भावन्योन्यं प्रेम बिहुवलौ अंगसंगादुत्पुलकावसौघं मुहुरुहतुः। सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं श्रुतम् उपगुह्य जहावाधिं तदङ्गस्पर्शनिर्वृता। पयः सुस्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरशुभो मुहुः। तं सशंसुर्जना राज्ञीं दिष्टया ते पुत्र आर्तिह्या। प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलं भुवः। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा। यदनुध्यानिनोन्तीरा मृत्युं जिज्ञुः सुदुर्जयं। लाल्यमानं जनैरेवं ध्रुवं सभ्रातरं नृपः। आरोप्य कर्णीं हृष्टः स्तूयमानो विशत्पुरम्। तत्र तत्रोपसंक्लप्तैर्लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः। चूतपल्लववासः शृङ्गमुक्तादामविलम्बिभिः उपस्कृतं प्रतिद्वारमपां कुम्भैः सदीपकैः। प्राकारैर्गोपुरागारैः सात्कुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद्विमानशिखरद्युभिः। मृष्टचत्वररथ्याट् मार्गं चन्दनचर्चितं। लाजाक्षतैः पुष्पफलैः तण्डुलैर्बलिभिर्युतं। ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदध्यम् अम्बुदुर्वा पुष्पफलानि च। उपद्रहुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः। शृण्वस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। महामणिव्रातमये सा तस्मिन् भवनोत्तमे। लालितो नितरां पित्रा न्यवसद्दिवि देववत्। पयः फेननिभाः शय्या दान्तारुक्मपरिच्छदाः। आसनानि महार्हाणि यत्र रौक्मा उपस्कराः। यत्र स्फटिककुडयेषु महामारकतेषु च मणिप्रदीपा आभान्ति ललना रत्नसंयुताः। उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायनमत्तमधुव्रतैः। वाप्यो वैदूर्यसोपानाः पद्मोत्पलकुमुद्वतीः। हंसकारण्डौकुलैर्जुष्टाश्चक्राह्वासारसैः। उत्तानपादो राजर्षिः प्रभावं तनयस्य तं। श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परं। वीक्षोढवयसं तं च प्रकृतीनां च सम्मतम्। अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम्। आत्मानं च प्रवशमाकलय्य विशाम्पतिः। वनं विरक्तः विमृशन्नात्मनो गतिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम 9मो अध्यायः।
बोलो वृंदावन बिहारी लाल की जय। गुरुदेव भगवान की जय। जय जय श्री सीताराम, जय जय श्री राधे। त्वदीयं वस्तु गुरुदेव भगवान तुभ्यमेव समर्पयेत्।